ॐ नमः हिरण्याय च प्रपद्याय च नमः किगंसिलाय च क्षयणाय च नमः कभर्धने च पुलस्तये च नमः गोष्ट्याय च गृह्याय च नमः स्थल्पाय च गेह्याय च नमः काट्याय च गक्परेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्काय च हरिच्याय च नमो लोप्याय च लप्याय च नम ऊन्याय च शून्याय च नमः पण्णाय च पण्णसिद्ध्याय च नमो पौरमाणाय च विघ्नते च नमो अगितते च प्रगितते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमः विचिन्तकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः।